श्री आदित्यकवचम्। अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः, अनुष्टुप् छन्दः, आदित्यो देवता, श्रृङ्बीजं, ऋं शक्तिः, सोमकीलकं, मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः। जपाकुसुमशङ्कासं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित् सर्वाभरणभूषित सप्तास्वरथवाहं तु मेरु चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं घृणिभिः परिसेवितं ध्यायेत् पठेत् सुवर्णाभ्यं सूर्यस्य कवचं मुदा। घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम्, आदित्यो लोचने पातु श्रुति पातु दिवाकरः, घ्राणं पातु सदा भानुः, मुखं पातु सदा रविः, जिह्वां पातु जगन्नेत्रः, कण्ठं पातु विभावसुः, स्कन्दो ग्रहपतिः पातु, भुजो पातु प्रभाकरः, करावब्जकरः पातु, हृदयं पातु नभोमणिः, द्वादशात्मा कटिं पातु, सविता पातु सकस्थिनी, उरु पातु सुरश्रेष्ठो, जानुनी पातु प्रभाकरः, जंघे मे पातु मार्तण्डो, गुल्फो पातु त्वविशाम्पतिः, पादो दिनमणिः पातु, पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यं भेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमालिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्र नारायण शङ्कराय संरक्तचूर्णं सुवर्णतोयं सुकुङ्कुमाभं सुकुसं सुपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। जपाकुसुमशङ्कासं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित् सर्वाभरणभूषित सप्तास्वरथवाहं तु मेरु चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं घृणिभिः परिसेवितं ध्यायेत् पठेत् सुवर्णाभ्यं सूर्यस्य कवचं मुदा। घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम्, आदित्यो लोचने पातु श्रुति पातु दिवाकरः, घ्राणं पातु सदा भानुः, मुखं पातु सदा रविः, जिह्वां पातु जगन्नेत्रः, कण्ठं पातु विभावसुः, स्कन्दो ग्रहपतिः पातु, भुजो पातु प्रभाकरः, करावब्जकरः पातु, हृदयं पातु नभोमणिः, द्वादशात्मा कटिं पातु, सविता पातु सकस्थिनी, उरु पातु सुरश्रेष्ठो, जानुनी पातु प्रभाकरः, जंघे मे पातु मार्तण्डो, गुल्फो पातु त्वविशाम्पतिः, पादो दिनमणिः पातु, पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यं भेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमालिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्र नारायण शङ्कराय संरक्तचूर्णं सुवर्णतोयं सुकुङ्कुमाभं सुकुसं सुपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। जपाकुसुमशङ्कासं द्विभुजं पद्महस्तकम्। सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं। माणिक्यरत्नखचित् सर्वाभरणभूषित। सप्तास्वरथवाहं तु मेरु चैव प्रदक्षिणं। देवासुरवरैर्वन्द्यं घृणिभिः परिसेवितं। ध्यायेत् पठेत् सुवर्णाभ्यं सूर्यस्य कवचं मुदा। घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम्। आदित्यो लोचने पातु श्रुति पातु दिवाकरः। घ्राणं पातु सदा भानुः मुखं पातु सदा रविः। जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः। स्कन्दो ग्रहपतिः पातु भुजो पातु प्रभाकरः। करावब्जकरः पातु हृदयं पातु नभो मणिः। द्वादशात्मा कटिं पातु सविता पातु सकस्थिनी। उरु पातु सुरश्रेष्ठो जानुनी पातु प्रभाकरः। जंघे मे पातु मार्तण्डो गुल्फो पातु त्वविशाम्पतिः। पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यं भेद्यं वज्रसन्निभं। सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम्। अनेकरत्नसंयुक्तं स्वर्णमालिक्यभूषणं। कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं। सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं। पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्र नारायण शङ्कराय। संरक्तचूर्णं सुवर्णतोयं सुकुङ्कुमाभं सुकुसं सुपुष्पं। प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। जपाकुसुमशङ्कासं द्विभुजं पद्महस्तकं। सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं। माणिक्यरत्नखचित् सर्वाभरणभूषित। सप्तास्वरथवाहं तु मेरु चैव प्रदक्षिणं। देवासुरवरैर्वन्द्यं घृणिभिः परिसेवितं। ध्यायेत् पठेत् सुवर्णाभ्यं सूर्यस्य कवचं मुदा। घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम्। आदित्यो लोचने पातु श्रुति पातु दिवाकरः। घ्राणं पातु सदा भानुः मुखं पातु सदा रविः। जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः। स्कन्दो ग्रहपतिः पातु भुजो पातु प्रभाकरः। करावब्जकरः पातु हृदयं पातु नभो मणिः। द्वादशात्मा कटिं पातु सविता पातु सकस्थिनी। उरु पातु सुरश्रेष्ठो जानुनी पातु प्रभाकरः। जंघे मे पातु मार्तण्डो गुल्फो पातु त्वविशाम्पतिः। पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यं भेद्यं वज्रसन्निभं। सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम्। अनेकरत्नसंयुक्तं स्वर्णमालिक्यभूषणं। कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं। सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं। पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्र नारायण शङ्कराय। संरक्तचूर्णं सुवर्णतोयं सुकुङ्कुमाभं सुकुसं सुपुष्पं। प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। जपाकुसुमशङ्कासं द्विभुजं पद्महस्तकं। सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं। माणिक्यरत्नखचित् सर्वाभरणभूषित। सप्तास्वरथवाहं तु मेरु चैव प्रदक्षिणं। देवासुरवरैर्वन्द्यं घृणिभिः परिसेवितं। ध्यायेत् पठेत् सुवर्णाभ्यं सूर्यस्य कवचं मुदा। घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम्। आदित्यो लोचने पातु श्रुति पातु दिवाकरः। घ्राणं पातु सदा भानुः मुखं पातु सदा रविः। जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः। स्कन्दो ग्रहपतिः पातु भुजो पातु प्रभाकरः। करावब्जकरः पातु हृदयं पातु नभोमणिः। द्वादशात्मा कटिं पातु सविता पातु सकस्थिनी। उरु पातु सुरश्रेष्ठो जानुनी पातु प्रभाकरः। जंघे मे पातु मार्तण्डो गुल्फो पातु त्वविशाम्पतिः। पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यं भेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम्। अनेकरत्नसंयुक्तं स्वर्णमालिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्र नारायण शङ्कराय संरक्तचूर्णं सुवर्णतोयं सुकुङ्कुमाभं सुकुसं सुपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। जपाकुसुमशङ्कासं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित् सर्वाभरणभूषित सप्तास्वरथवाहं तु मेरु चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं घृणभिः परिसेवितं ध्यायेत् पठेत् सुवर्णाभ्यं सूर्यस्य कवचं मुदा। घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम्। आदित्यो लोचने पातु श्रुति पातु दिवाकरः। घ्राणं पातु सदा भानुः मुखं पातु सदा रविः। जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः। स्कन्दो ग्रहपतिः पातु भुजो पातु प्रभाकरः। करावब्जकरः पातु हृदयं पातु नभोमणिः। द्वादशात्मा कटिं पातु सविता पातु सकस्थिनी। उरु पातु सुरश्रेष्ठो जानुनी पातु प्रभाकरः। जंघे मे पातु मार्तण्डो गुल्फो पातु त्वविशाम्पतिः। पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यं भेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम्। अनेकरत्नसंयुक्तं स्वर्णमालिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्र नारायण शङ्कराय संरक्तचूर्णं सुवर्णतोयं सुकुङ्कुमाभं सुकुसं सुपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। जपाकुसुमशङ्कासं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित् सर्वाभरणभूषित सप्तास्वरथवाहं तु मेरु चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं घृणभिः परिसेवितं ध्यायेत् पठेत् सुवर्णाभ्यं सूर्यस्य कवचं मुदा। घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम्। आदित्यो लोचने पातु श्रुति पातु दिवाकरः। घ्राणं पातु सदा भानुः मुखं पातु सदा रविः। जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः। स्कन्दो ग्रहपतिः पातु भुजो पातु प्रभाकरः। करावब्जकरः पातु हृदयं पातु नभोमणिः। द्वादशात्मा कटिं पातु। सविता पातु सकस्थिनी। उरु पातु सुरश्रेष्ठो जानुनी पातु प्रभाकरः। जंघे मे पातु मार्तण्डो गुल्फो पातु त्वविसांपतिः। पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यं भेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम्। अनेकरत्नसंयुक्तं स्वर्णमालिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्र नारायण शङ्कराय संरक्तचूर्णं सुवर्णतोयं सुकुङ्कुमाभं सुकुसं सुपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। जपाकुसुमशङ्कासं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित् सर्वाभरणभूषित सप्तास्वरथवाहं तु मेरु चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं घृणिभिः परिसेवितं ध्यायेत् पठेत् सुवर्णाभ्यं सूर्यस्य कवचं मुदा। घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम्। आदित्यो लोचने पातु श्रुति पातु दिवाकरः। घ्राणं पातु सदा भानुः मुखं पातु सदा रविः। जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः। स्कन्दो ग्रहपतिः पातु भुजो पातु प्रभाकरः। करावब्जकरः पातु हृदयं पातु नभो मणिः। द्वादशात्मा कटिं पातु सविता पातु सकस्थिनी। उरु पातु सुरश्रेष्ठो जानुनी पातु प्रभाकरः। जंघे मे पातु मार्तण्डो गुल्फो पातु त्वविसांपतिः। पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यं भेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम्। अनेकरत्नसंयुक्तं स्वर्णमालिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्र नारायण शङ्कराय संरक्तचूर्णं सुवर्णतोयं सुकुङ्कुमाभं सुकुसं सुपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। जपाकुसुमशङ्कासं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित् सर्वाभरणभूषित सप्तास्वरथवाहं तु मेरु चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं घृणिभिः परिसेवितं ध्यायेत् पठेत् सुवर्णाभ्यं सूर्यस्य कवचं मुदा। घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम्। आदित्यो लोचने पातु श्रुति पातु दिवाकरः। घ्राणं पातु सदा भानुः मुखं पातु सदा रविः। जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः। स्कन्दो ग्रहपतिः पातु भुजो पातु प्रभाकरः। करावब्जकरः पातु हृदयं पातु नभो मणिः। द्वादशात्मा कटिं पातु सविता पातु सकस्थिनी। उरु पातु सुरश्रेष्ठो जानुनी पातु प्रभाकरः। जंघे मे पातु मार्तण्डो गुल्फो पातु त्वविसांपतिः। पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यं भेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमालिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्र नारायण शङ्कराय संरक्तचूर्णं सुवर्णतोयं सुकुङ्कुमाभं सुकुसं सुपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। जपाकुसुमशङ्कासं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित् सर्वाभरणभूषित सप्तास्वरथवाहं तु मेरु चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं घृणभिः परिसेवितं ध्यायेत् पठेत् सुवर्णाभ्यं सूर्यस्य कवचं मुदा। घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः स्कन्दो ग्रहपतिः पातु भुजो पातु प्रभाकरः करावब्जकरः पातु हृदयं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सकस्थिनी उरु पातु सुरश्रेष्ठो जानुनी पातु प्रभाकरः जंघे मे पातु मार्तण्डो गुल्फो पातु त्वविशाम्पतिः पादो दिनमणिः पातु पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यं भेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमालिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्र नारायण शङ्कराय संरक्तचूर्णं सुवर्णतोयं सुकुङ्कुमाभं सुकुसं सुपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। जपाकुसुमशङ्कासं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित् सर्वाभरणभूषित सप्तास्वरथवाहं तु मेरु चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं घृणभिः परिसेवितं ध्यायेत् पठेत् सुवर्णाभ्यं सूर्यस्य कवचं मुदा। घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः स्कन्दो ग्रहपतिः पातु भुजो पातु प्रभाकरः करावब्जकरः पातु हृदयं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सकस्थिनी उरु पातु सुरश्रेष्ठो जानुनी पातु प्रभाकरः जंघे मे पातु मार्तण्डो गुल्फो पातु त्वविशाम्पतिः पादो दिनमणिः पातु पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यं भेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमालिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय। ब्रह्मेन्द्र नारायण शङ्कराय। संरक्तचूर्णं सुवर्णतोयं सुकुङ्कुमाभं सुकुशं सुपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। इति श्री आदित्यकवचं सम्पूर्णम्।